ನಮಸ್ಕಾರ ಭಕ್ತರೆ ಇವತ್ತು ಸಿದ್ಧಿಯೋಗದ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ಇವತ್ತು ನಾವು ಶ್ರೀ ಗಣೇಶ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ಯೋಗಿಗಳು ಬರೆದಿರುವುದು ಮತ್ತು ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಗಣೇಶ ಪಂಚಾಮರ ಸ್ತುತಿ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ನೂರ ಎಂಟು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಸಕಲ ಕಾರ್ಯಗಳಲ್ಲಿ ವಿಘ್ನಗಳಿಲ್ಲದೆ ಗೆಲುವು ದೊರೆಯುತ್ತದೆ ಮನೋಕಾಮನೆಗಳು ಈಡೇರುತ್ತವೆ ಸಂಕಷ್ಟಗಳು ನಾಶವಾಗುತ್ತವೆ ಗಣೇಶ ದೇವರ ಭಕ್ತಿ ಮಾಡುವ ಮನಸ್ಸು ಬರುತ್ತದೆ ಆದರೆ ಈ ಫಲ ದೊರೆಯಲು ಗಣೇಶ ದೇವರ ಈ ಮಂತ್ರವನ್ನು ನಿರಂತರವಾಗಿ ಕೇಳುತ್ತಿರಬೇಕು ಮತ್ತು ಚಿತ್ತ ಶುದ್ಧಿ ಅಂದರೆ ಮನಸ್ಸು ಶುದ್ಧವಾಗುತ್ತದೆ ಇವತ್ತಿನ ಜ್ಞಾನಾಮೃತ ಹೀಗಿದೆ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಹೇಳುತ್ತಾರೆ ನಿಮಗೆ ಏನು ಬೇಕೋ ಅದಕ್ಕಾಗಿ ಹೋರಾಡಿ ಒಂದು ವೇಳೆ ನೀವು ಹೋರಾಡದಿದ್ದರೆ ನಂತರ ನೀವು ಬಯಸಿದ್ದು ನಿಮಗೆ ಸಿಗದಿದ್ದರೂ ಕೂಡ ನೀವು ಅದರ ಬಗ್ಗೆ ಯೋಚಿಸಿ ಅಳಬೇಡಿ ಎಂದು ಭಕ್ತರೆ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಓಂ ಗಂ ಗಣಪತಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ನಿರಂತರಾಯ ಸಿದ್ಧಿದಂ ಸಮ್ಮತಂ निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरं गणेशभक्तिशुद्धचित्तवृत्तयः शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरं गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदं चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदं चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति निरन्तराय सिद्धिदं चिरन्तनोक्तिसम्मतम् निरन्तरं गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदं चिरन्तनोक्तिसम्मतम् निरन्तरं गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदं चिरन्तनोक्तिसम्मतम् निरन्तरं गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदं चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदं चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्त निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदं चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्त निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्ध निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्ध चित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदम् चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्ति शुद्धचित्तवृत्तयः निरन्तराय सिद्धिदं चिरन्तनोक्तिसम्मतम् निरन्तरम् गणेशभक्तिशुद्धचित्तवृत्तयः